ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धान्त कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे यद्यद् अस्माभिः पठितं तत् सकृत् स्मरामः। तत्र स्त्रियाः पुंवद्भाषितपुंसकादनुं स्त्रियामपूर्णीय प्रियादिषु इत्यस्मिन् सूत्रे त्रिपद बहुव्रीहिः इत्यस्य व्यवस्था अस्माभिः पठ्यमाना वर्तते। तत्र बहुव्रीहौ पूर्वपदद्वयं यदा विशेषणत्वेन प्रयुज्यते तत्र कस्यचित् एकस्य एव अन्यपदार्थस्य विशेषणद्वयं यदा भवति, जरति चित्रा जरति गौः यस्य सः चित्रा जरद्गुः भवति इति भाष्य प्रामाण्यं पुरस्कृत्य तत्र मध्यस्थस्य पदस्य एव पुंवद्भावः भवति इति अस्माभिः गतपाठे प्रतिपादितम्। ततश्च यत्र बहुव्रीहौ पूर्वपदं द्वन्द्वगतं भवति, द्वन्द्वसमासस्थं भवति, तत्र अपि उपान्त्यस्य नाम आहत्य बहुव्रीहौ यदा सः द्वन्द्वः प्रविशति, यथा चित्रा जरत्यौ गावौ यस्य सः चित्रा जरद्गुः, अत्र विद्यमानः द्वन्द्वः यदा बहुव्रीहिं प्रविशति, बहुव्रीहौ वा प्रविशति, तदा तत्रापि उपान्त्यस्य जरति इति शब्दस्य, उपान्त्यस्य अपि च मध्यस्थस्य जरति इत्यस्य शब्दस्य पुंवद्भावः भवति इत्यसौ विषयः अपि अस्माभिः तत्र सविस्तरं भाष्यस्य पट्वी मृदुभार्यः इत्युदाहरणमादाय गतपाठे विचारः कृतः वर्तते। अधुना तत्र ततः परं च अस्माभिः कर्मधारय पूर्वपदे द्वयोः अपि पुंवत्वं भवति इति एषः विचारः अपि पठितः। तत्र जरच्चित्रा गौः यस्य, तत्र जरच्चित्रा इत्यत्र कर्मधारय समासः भवति। तस्य कर्मधारयस्थस्य पदस्य तत्र पुंवद्भावः भवति। तत्र आदौ चित्रा इत्यस्य पुंवद्भावः, जरच्चित्रा गुः इत्यत्र आदौ जरति इत्यस्य पुंवद्भावः पुंवत्कर्मधारय जातीयदेशीयेषु इत्यनेन भवति। ततः तस्य कर्मधारयस्य बहुव्रीहौ प्रविष्टत्वात्, अर्थात् जरच्चित्रा गौर्यस्य इति बहुव्रीहौ प्रविष्टत्वात् उपान्त्यस्य चित्रा इत्यस्यापि पुंवद्भावद्वारा स्त्रियाः पुंवद्भाषित इत्यनेन तत्र जरच्चित्रगुः इति भवति। अर्थात् पूर्वपदं कर्मधारयस्थं यदि वर्तते, कर्मधारय समास निष्पन्नं यदि वर्तते क्व बहुव्रीहौ, तर्हि तत्र द्वयोः अपि पदयोः विशेषणभूतयोः समासः भवति। एकवार प्रथमस्य पुंवत्कर्मधारय जातीय देशीयेषु इत्यनेन, द्वितीयस्य तु स्त्रियाः पुंवद्भाषितपुंसकादनुम् इत्यनेन। अतः
जरच्चित्रगुः इति भवति। यदि तत्र चित्रा इति अव्ययं पूर्वं स्थाप्यते तर्हि चित्रजरद्गुः इति वा तत्र प्रयोगः अस्माभिः अवगन्तव्यः। एतावान् विषयः अस्माभिः पठितः। अयञ्च विषयः इदानीं नितान्तं बुद्धौ भवेत्, यतोहि अस्य विषयस्य बुद्धौ स्थितेः परमेव वयं तत्र अग्रिमं विचारम् अवगन्तुं शक्ष्यामः। अग्रे किं कथयति, कर्मधारयोत्तरपदे तु चित्रजरद्गवीकः इति उदाहरणं भवति इति अर्थः। तत्र कर्मधारय पूर्वपदत्वे तु उभयोः अपि कर्मधारयस्थयोः पदयोः पूर्वपद बहुव्रीहौ पूर्वपदरूपयोः पुंवत्वस्य उदाहरणं तु दृष्टमेव। इदानीं तादृशम् उदाहरणं द्रष्टव्यं वर्तते यत्र उत्तरपदं कर्मधारयस्थं वर्तते। नाम पूर्वपदं नाम क्व बहुव्रीहौ, नाम बहुव्रीहौ पूर्वम् एकमेव पदं वर्तते, उत्तरपदं यद् वर्तते तत् समस्तपदं वर्तते, तच्च कर्मधारयस्थं वर्तते। तत्र यद्रूपं भवति तद्रूपं भवति चित्रजरद्गवीकः इति। तत्र कथं तद्रूपं लभ्यते इत्यस्मिन् विषये इदानीं सिद्धान्तपूर्वकं प्रक्रियागतः पक्षः चिन्तनीयः वर्तते। तत्र कथयति, जरती चासौ गौश्च खलु कर्मधारयः अस्ति। तत्र गोरतद्धितलुकि इति टचि टच प्रत्ययः क्रियते। जरती गो टच अवादेशे टचः अवशिष्यते, अतः गो शब्दस्य अवादेशः। जरति गौ जरति गव पुंवत्कर्मधारय जातीय देशीयेषु इत्यनेन जरति शब्दस्य पुंवत्वे जरद्गव इति आयाति, एवं खलु। पुंवत्वे ङीपः निवृत्तौ, नाम जरति इत्यत्र यः ङीप् श्रूयते तस्य निवृत्तौ सत्याम् टित्वात् ङीपि, पुनः टित्वात् तत्र ङीप् भवति जरद्गव इति शब्दात्। जरद्गव इ भत्वात् यस्य च इत्यनेन जरद्गव इत्यत्र वकारोत्तर अकारलोपः। जरद्गव इ जरद्गवी इति जरद्गवी शब्दः, एवं किल। अयञ्च शब्दः तत्र कर्मधारयत्वं भजते। अत्र कर्मधारय तत्पुरुषात् टचि सति अयं शब्दः लब्धः वर्तते, कर्मधारयः वर्तते। ततश्च चित्राजरद्गवीयस्य एवं खलु। बहुव्रीहौ इदानीं तस्य निवेशः क्रियमाणः वर्तते, कस्य, कर्मधारयस्य। चित्राजरद्गवीयस्य इति कर्मधारयोत्तरपदके बहुव्रीहौ नद्युरुतश्च अचिरेण एव सूत्रम् अस्माभिः पठिष्यते अग्रे। एतत् प्रपञ्चे एव, कस्मिन् प्रपञ्चे, स्त्रियाः पुंवद्भाषित इत्यस्य प्रत्युदाहरणप्रपञ्चे अग्रे पठिष्यते। अतः प्रकृते तत्र चित्राजरद्गवीयस्य इति कर्मधारयोत्तरपदके बहुव्रीहौ तत्र नद्युरुतश्च इति कपि, नाम कप् प्रत्ययः तेन विधीयते। केन? नद्युरुतश्च इत्यनेन सूत्रेण, एवं खलु। अतः तत्र का स्थितिः जायते? चित्रा जरद्गवी कप्, कपः तत्र क इति अवशिष्यते, एवं खलु। नद्युरुतश्च इत्यनेन तत्र यः कप् प्रत्ययः क्रियते सः कप् प्रत्ययः
समासान्तः वर्तते बहुव्रीहि समासात् एव भवति तत्र नद्युत्तरपदात् ऋदन्तोत्तरपदाच्च बहुव्रीहेः कप प्रत्ययः भवति। प्रकृते नदी संज्ञकोत्तरपदं वर्तते जरति तत्र जरति जरद्गवी इति। कुतः? यतः तत्र ईकारान्तत्वं वर्तते। ईकारान्तानां तत्र नदीसंज्ञाविधानम् अस्माभिः शब्दाधिकारप्रकरणे पठितम् आसीत्, तद् बुद्धौ स्थापनीयम्। अतः अस्तु, विशेषस्तु एतत् सूत्रस्य अग्रे वक्ष्यते। कस्य? नद्युरुतश्च इत्यस्य। अस्तु, तर्हि प्रकृते बहुव्रीहेः समासान्तः कप् विहितः। का स्थितिः जाता? चित्रा जरद्गवी कपु इति। अग्रे कथयति चित्रा शब्दस्य स्त्रियाः पुंवद्भाषितपुंसकादनौ स्त्रियाः पूर्णे प्रियादिषु इति पुंवत्वे। एवं खलु? यतः चित्रा इत्यत्र तुल्यप्रवृत्तिनिमित्तत्वात् भाषितपुंसकत्वं तस्य वर्तते। स्त्रीलिङ्गस्थं पदं जरद्गवी इति परे अस्ति, अतः पुंवद्भावः भवति। एवं खलु? चित्रजरद्गवीक इति रूपम् इत्यर्थः। अतः चित्रजरद्गवीकः इति रूपं कर्मधारयोत्तरपदबहुव्रीहौ ज्ञातव्यम् इति। इमानि साध्यमानानि रूपाणि तु सर्वाणि उपलक्षणभूतानि वर्तन्ते। अस्माभिः अन्यानि अपि एवमेव रूपाणि विचिन्त्य निर्मातुं शक्यन्ते। अपि च तेषां विशिष्टः प्रयोगः कश्चन लेखने, पठने, वदने वा कर्तुं शक्यते खलु। इदानीं कानिचन प्रत्युदाहरणानि प्रस्तूयमानानि वर्तन्ते। तत्र पृच्छति किम्? स्त्रियाः किमिति? क्व सूत्रे स्त्रियाः पुंवद्भाषितपुंसकादनौ स्त्रियामपूर्णे प्रियादिषु इत्यत्र इत्यस्मिन् सूत्रे स्त्रियाः इति न पठ्यते यदि, तर्हि का आपत्तिः? अथवा स्त्रियाः इति कुतः पठ्यते? तत्र स्त्रियाः इत्यनेन स्त्रीलिङ्गस्य ग्रहणं क्रियते इति अस्माभिः पूर्वमेव स्पष्टीकृतं वर्तते। स्त्रीलिङ्गं पूर्वपदं नास्ति यदि अन्यदेव लिङ्गे यदि वर्तते तदापि तत्र पुंवद्भावः यथा न स्यात्, तदर्थं स्त्रियाः इति पठ्यते। अस्तु, किं तादृशमुदाहरणं यत्र स्त्रियाः इति पदाभावे पुंवद्भावप्राप्तिः जायते, अनिष्टत्वं लभ्यते चेत् तद् उच्यमानं वर्तते। ततः पूर्वं कथयति षष्ठ्यन्तस्य प्रश्नः। नाम सूत्रे षष्ठ्यन्तं यत् स्त्रियाः इति प्रयुक्तम्, एकं षष्ठ्यन्तं वर्तते, एकं सप्तम्यन्तं वर्तते। सप्तम्यन्तं स्त्रियाम् इति वर्तते। अतः षष्ठ्यन्तस्य स्त्रियाः इति प्रथमस्य एव सूत्रे विद्यमानस्य पदस्य कृते अयं प्रश्नः। नाम तत् कुतः पठ्यते? तन्नास्ति इति चेत् कापत्तिः इति चेत् ग्रामणि कुलं दृष्टिः अस्य इति ग्रामणि दृष्टिः इति भवति खलु। तत्र कथयति ग्रामणी शब्दस्य नपुंसकत्वे। ग्रामणी शब्दस्यापि तत्र भाषितपुंसकत्वं वर्तते। कुतः? तुल्यप्रवृत्तिनिमित्तकत्वात्। कथयति ग्रामणी शब्दस्य नपुंसकत्वे ह्रस्वो नपुंसके प्रातिपदिकस्य इति ह्रस्वे ग्रामणी शब्दः इदन्तः, नाम ग्रामणी शब्दः इकारान्तः सम्पद्यते इत्यर्थः। अग्रे कथयति कुलशब्दः नपुंसकस्फोरणार्थः मध्ये। ग्रामणी शब्दः नपुंसकलिङ्गे वर्तते इति कृत्वा कुलशब्दः तत्र नपुंसकस्फोरणाय प्रयुक्तः वर्तते। यद्यपि सः न बहुव्रीहि प्रविष्टः। बहुव्रीहि समासस्थो प्रकृते षष्ठ्यर्थे बहुव्रीहि समासस्थो ग्रामणी दृष्टिः
इत्यस्मिन् इत्यनयोः पदयोः एव कर्तव्यः वर्तते। तत्र ग्रामणीति नपुंसकलिङ्गे वर्तते इति एतं विषयं स्फोरयितुं प्रकृते कुलम् इति ग्रामणी इत्यस्य विशेषणं किञ्चन मध्ये प्रदत्तं वर्तते। अस्तु, अग्रे कथयति दृष्टिशब्देन नेत्रस्थापन्नं विवक्षितम् खलु। प्रकृते दृष्टि इति यः शब्दः वर्तते क्तिन् प्रत्ययान्तः स्वतन्त्रः नित्यस्त्रीलिङ्गः। स्वतन्त्रः नाम समासे अप्रविष्टः नित्यस्त्रीलिङ्गः। बहुव्रीहौ तु समस्तपदत्वेन तस्य पुल्लिङ्गत्वं समुत्पत्स्यते, परन्तु स्वतन्त्रः एकाकी दृष्टिशब्दः क्तिन् प्रत्ययान्तत्वात् स्त्रीलिङ्गः। अपि च तत्र प्रकृते नेत्रस्थानापन्नं विवक्षितं वर्तते केन दृष्टिः इत्यनेन। अतः तत्र अस्य सरलतया अर्थः यदि कर्तव्यः, अर्थः यदि ज्ञातव्यः, तर्हि नाम ग्रामणी दृष्टिः यस्य, ग्रामणी तत्र ग्रामणी किञ्चन कुलं वर्तते खलु। ग्रामं नयति इति ग्रामणीः इति पुल्लिङ्गे साधयामः। अतः इदं यत् कुलं वर्तते तद् ग्रामणी वर्तते, नपुंसकलिङ्गे वर्तते इति। तत् कुलं यद् ग्रामणी वर्तते तत् अस्य नेत्रस्थानापन्नं वर्तते इति। दृष्टिः नाम नेत्रस्थाने आपन्नं वर्तते, नेत्रस्थाने प्राप्तं वर्तते। कस्यचित् राज्ञः वा अन्यस्य वा भवितुमर्हति। नाम इदं कुलं तत्र नेत्रस्थानापन्नं नाम तत्र नाम अस्य दृष्टौ आगतं वर्तते इत्यर्थः। सः नाम अस्य दृष्टौ इदं कुलम् अस्ति। अतः राजा कदाचित् अस्य कुलस्य उद्धारं कुर्यात् अथवा कञ्चन विशेषं वदेत् वा दण्डं दद्यात् वा तत्सर्वं प्रसङ्गानुसारम् अस्माभिः तत्र उदाहरणस्य समन्वयनं कर्तव्यम्, अर्थसमन्वयनं कर्तव्यम्। अस्तु, प्रक्रियागते विचारे प्रविशामः। तत्र ग्रामणी दृष्टिः अस्य इत्येव विग्रहः, एवं खलु। कुलशब्दस्तु तत्र नपुंसकत्वस्फोरणाय उक्तः इति उक्तमेव। स्त्रियाः इत्यभावे नाम सूत्रे यदि स्त्रियाः इति पदनिवेशः न क्रियेत, ग्रामणी शब्दस्य पुंवत्वे तर्हि तु नपुंसकलिङ्गे विद्यमानस्यापि भाषितपुंसकशब्दस्य पुंवत्वं भविष्यति यदि स्त्रियाः इति शब्दः न स्यात्। तर्हि पुंवत्वं यदि ग्रामणी शब्देन प्रकृते प्राप्तः तर्हि नपुंसक ह्रस्वनिवृत्तौ खलु। ह्रस्वनपुंसके प्रातिपदिकस्य इत्यनेन यः तत्र ह्रस्वः जातः वर्तते तन्निवृत्तौ ग्रामणी कुलं तत्र बहुव्रीहौ ग्रामणी इत्यत्र पुंवत्वात् दीर्घ ईकारान्तत्वं श्रूयेत। ग्रामणी कुलम् इति श्रूयेत, तत्तु नापेक्षितम्। अपेक्षितं ह्रस्व ईकारान्त पूर्वपदत्वमेव। ग्रामणि कुलम्, ग्रामणि दृष्टिः। परन्तु अत्र पुनः अस्य भ्रमः जातः वर्तते व्याख्यातुः, अथवा तद् अनवधानात् जातं वर्तते। इदं परिष्करणीयम्। एकक्षणं किम् नपुंसक ह्रस्ववृत्तौ ग्रामणी कुलम् इति लिखितवान्। नैव नैव नैव, ग्रामणी दृष्टिः इति स्यात् इति वक्तव्यम्, अन्यथा एतद् गडबड् भवति। एतत् किञ्चित् एकक्षणं परिष्कृत्य लिखन्नस्मि। अत्र फुट्नोट् यच्छन्नस्मि। एकम् इति कृत्वा अधः ग्रामणी दीर्घ ईकार दृष्टिः इति अनष्टप्रयोगः स्यात् इति वक्तव्यम्। सः कुलशब्दः यः नपुंसकत्वस्फोरणाय स्वीकृतः तदेव स्वीकृत्य प्रकृतिप्रवृत्तः वर्तते। बहुव्रीहि समास निष्पन्नं पदं कथयितुं तत्तु न युज्यते। अतः अत्र भवन्तः श्रोतारः
इदं परिष्कुर्युः नाम ग्रामणी कुलम् इत्यत्र कुलम् इति न ग्रामणी दृष्टिः इति स्यात् इति भावः। अस्तु, इदं परिष्कृत्य अधुना अवगच्छन्तु यत् स्त्रियाः इति पदस्य तत्र चारितार्थ्यम् अस्ति भोः। अतः स्त्रीलिङ्गे विद्यमानस्य पूर्वपदस्य भाषितपुंस्कस्य शब्दस्य एव तत्र पुंवदभावः भवति, न तु तत्र नपुंसकलिङ्गे विद्यमानस्य पुंवदभावः भवति इति एतावता प्रतिपादितम्। अस्मिन् प्रत्युदाहरणे स्त्रियाः इति पदस्य पदचारितार्थ्यं दृष्टम्, प्रयोजनं दृष्टम् एवं किल अग्रे उच्यते अन्यत् प्रत्युदाहरणम्। स्त्रियाः पुंवद्भाषितपुंस्कात् अनूङ् इत्युक्तं खलु, तत्र भाषितपुंस्कात् इति नोच्येत यदि पृच्छति, भाषितपुंस्कात् किम्, भाषितपुंस्कात् इति यदि नोच्येत तर्हि कापत्तिः चेत् तत्र उच्यते आपत्तिरस्ति भोः, यः शब्दः भाषितपुंस्कः नास्ति स शब्दः अपि नित्यस्त्रीलिङ्गे विद्यमानः पुंवत्वं प्राप्स्यति, तत्तु नापेक्षितम्, अतः भाषितपुंस्कात् इत्युक्तम्। अस्तु, कोऽसौ शब्दः, यः नित्यस्त्रीलिङ्गः सन् बहुव्रीहौ पूर्वपदत्वेन लभ्यते, अपि च भाषितपुंस्कात् इति पदाभावे यस्य पुंवद्भावापत्तिः चेत् तद् उदाहरति किम्? गङ्गाभार्य इति तत्र कथयति, अत्र गङ्गाशब्दस्य नित्यस्त्रीलिङ्गतया भाषितपुंस्कत्वाभावात् न पुंवत्वम् इति भावः। एवं खलु, गङ्गाशब्दः नित्यस्त्रीलिङ्गे वर्तते, पुल्लिङ्गे नास्ति, नपुंसकलिङ्गे नास्ति, तत्र विद्यमानं प्रवृत्तिनिमित्तकत्वं च लिङ्गान्तरे न व्यवह्रियते। अतः अयं शब्दः भाषितपुंस्कः नास्ति। अतः भाषितपुंस्कादनोङ् इत्यस्मिन् पदे भाषितपुंस्काद इति यदि न श्रूयेत तर्हि अथवा नोच्येत तर्हि अभाषितपुंस्कस्य गङ्गादिनित्यस्त्रीलिङ्गस्य शब्दस्यापि तत्र पुंवद्भावः स्यात्। गङ्गभार्यः, कथमत्र विग्रहः? गङ्गाभार्या यस्य सः गङ्गाभार्यः इत्येव, अन्यथा भाषितपुंस्कादिति पदाभावे गङ्गभार्यः इति अनिष्टः प्रयोगः लभ्येत, तत्तु न प्रतिप्रसूयेत इति एतदर्थम् तत्र भाषितपुंस्कात् इत्यस्य पदस्य निवेशः सूत्रे कृतः वर्तते इत्यर्थः। एवं खलु, इदानीम् अग्रे अन्यत् प्रत्युदाहरणं चिन्त्यते। एकैकस्य पदस्य चारितार्थ्यविषये सम्यक्तया आलोड्य इतोपि अस्माकं बुद्धौ स्त्रियाः पुंवद्भाषित इत्यादि सूत्रस्य अर्थदार्ढ्यम् उपस्थाप्यमानं वर्तते ग्रन्थकारेण प्रत्युदाहरणविचारपूर्वकमपि। कथयति अनूङ् किम्, एवं खलु, ऊङः अभावः अनूङ् अभावः, भाषितपुंस्कात् परः अनूङ् नास्ति यस्याः सा भाषितपुंस्कादनूङ् इति खलु अस्माभिः पठितम् आसीत्। नाम तत्र पूर्वपदं यद् वर्तते तद् ऊङ् प्रत्ययान्तः न स्यात् स्त्रीलिङ्गः, पूर्वपदे विद्यमानः शब्दः खलु। यदि तु ऊङ् प्रत्ययान्तः अस्ति तर्हि पुंवद्भावो न भवति इति। ऊङ् प्रत्ययान्तः नास्ति तर्हि एव पुंवद्भावः भवति इत्यर्थः। अस्तु, तर्हि अनूङ् इति पदनिवेशः सूत्रे न क्रियेत, तर्हि किं स्यात्? तर्हि वामोरुभार्यः इत्यत्र पूर्वपदस्य वामोरु इति ऊङन्तस्यापि पुंवद्भावः स्यात्, यस्तु नापेक्षितः। प्रकृतिपुंवद्भावः यदि स्यात् तर्हि वामोरु इति ह्रस्व ऊकारश्रवणापत्तिः,
ऊङ् रहित प्रयोग श्रवणापत्तिः वामोरुभार्यः इति स्यात् तत्तु नापेक्षितं रूपं तु वामोरुभार्यः इत्येव अपेक्षितम् अतः तदर्थं तत्र अनूङ् इति निषेधः वक्तव्यः इत्यर्थः कथयति अग्रे प्रक्रियाक्रमम् वामौ अर्थात् सुन्दरौ ऊरू ऊरुः नाम जघनदेशविशेषः वामौ सुन्दरौ वामौ अर्थात् सुन्दरौ ऊरू यस्याः इति बहुव्रीहिः नाम प्रकृते पूर्वपदे अपि बहुव्रीहिः एव वर्तते क्व वामोरूः इति पुनः समग्रे पदे नाम बहुव्रीहिः गर्भबहुव्रीहिः अस्ति एषः इदमुदाहरणं किं वामोरू भार्यः इदमुदाहरणं कुतः यतः अत्र पूर्वपदे आदौ बहुव्रीहिः समासः समासेन वामोरूः इति शब्दः इति पदं निर्मितं भवति अस्तु वामौ ऊरू यस्याः सा वामोरूः इति भवति तत्र वामोरु इति शब्दात् अस्माभिः स्त्रीलिङ्गप्रत्यये प्रकरणे सूत्रं पठितम् आसीत् भवन्तः स्मरेयुः संहितशफलक्षणवामादेश्च इत्यूङ् अनेन सूत्रेण ऊङ् इति प्रत्ययः भवति वामोरु ऊ सवर्णदीर्घे सति वामोरु लिङ्गविशिष्टपरिभाषया प्रातिपदिकत्वात् सुप्रत्ययः आयाति वामोरूः इति रूपं सिद्ध्यति इति सर्वम् अस्माभिः पूर्वं पठितं वर्तते ततः अत्र विग्रहः क्रियते किं वामोरूः भार्या यस्य नाम यस्य भार्या तादृशी वर्तते यस्याः ऊरू वामौ अर्थात् सुन्दरौ स्तः सः वामोरू भार्यः भवति इति तत्र तदन्तस्य पुंवत्वे नाम अनूङ् निषेधः नोच्येत तर्हि तदन्तस्य नाम ऊङन्तस्य पुंवत्वे सति ऊङः निवृत्तौ यदा स्त्रीत्वं निवृत्तं तदा स्त्रीनिमित्तं निमित्तीकृत्य स्त्रीनिमित्तीकृत्य नाम स्त्रीलिङ्गं निमित्तीकृत्य आगतः प्रत्ययोऽपि खलु तत्र निर्वर्त्स्यति अतः तत्र ऊङः निवृत्तौ वामोरुभार्यः तदेव ह्रस्व उकारान्तपूर्वपद बहुव्रीहिः स्यात् वामोरुभार्य इति पूर्वपदम् उदन्तमेव स्यादिति भावः पूर्वपदस्य ह्रस्व उकारान्तत्वमेव स्यात् तत्तु नापेक्षितं तद् अनिष्टम् अतः तन्मा भूत् अर्थात् ऊङन्तस्यापि स्त्रीलिङ्गे विद्यमानस्य पुंवद्भावः यथा न स्यात् तदर्थं तत्र अनूङ् इति निषेधनिवेशः सूत्रे कृतः वर्तते इत्यर्थः एवं किल इदानीम् अन्यस्य अवशिष्टस्य पदस्य तत्र प्रत्युदाहरणविचारः क्रियते तच्च पदं किम् इति चेत् स्त्रियाम् इति सप्तम्यन्तं यद्वर्तते स्त्रियाम् किमिति कथयति अग्रे सप्तम्यन्तस्य प्रश्नः स्त्रीशब्दः सूत्रे षष्ठ्यन्तो विपठितः आद्यपदत्वेन अपि च सप्तम्यन्तत्वेनापि पठितः सूत्रस्य तत्र सूत्रस्य मध्ये द्विः स्त्रीशब्दः पठितः अतः सप्तम्यन्तं यत् पदं पठितं तत्र तत् किमर्थं तस्य किं प्रयोजनं तस्य प्रयोजनं नाम स्त्रीलिङ्गे विद्यमाने शब्दे परतः एव तत्र पूर्वं विद्यमानस्य तत्र पुंवदभावः भवति इति यदि तत्र परन्तु एकक्षणम् अत्र अहं किञ्चित् एतत् प्रत्युदाहरणविचारात् पूर्वं व्याख्यात्रा मूले उक्तं ततः पूर्वं मूले अन्यः प्रत्युदाहरणविचारः यः कृतः तद् आदौ स्पष्टीकुर्वन् अस्मि एतत् प्रत्युदाहरणं पश्चात् पश्यामः व्याख्यात्रा त्यक्तं प्रत्युदाहरणं परन्तु मूले तु उक्तं वर्तते एकं प्रत्युदाहरणं तदादौ चिन्तयामः किमुक्तम्
समानाधिकरणे किम् इति यतः क्रमेण गच्छन्नस्ति खलु ग्रन्थकारः तत्र विशेषाभावात् व्याख्यात्रा नोक्तम् अतः कृत्वा चिन्ता नास्ति वयं तु चिन्तयामः समानाधिकरणे नाम स्त्रियाः पुंवद्भाषितपुंसकादनूं समानाधिकरणे स्त्रियामपूर्णे प्रियादिषु समानाधिकरणे इति कुतः उक्तम् नाम पूर्वोत्तरपदयोः सामानाधिकरण्यमपि स्यात् भोः नान्यथा इति तत्र उच्यते किम् कल्याण्याः माता कल्याणी माता प्रकृते षष्ठी समासः वर्तते एवं खलु यतो हि तत्र स्त्रियाः पुंवद्भाषितपुंसकादनम् इत्यनेन अयं पुंवद्भावः तत्र बहुव्रीहि समासे एव भवतु इति तु नोक्तं वर्तते तद्बुद्धौ स्थापनीयम् बहुव्रीहौ एव तद्भवतु इति तु नोक्तं वर्तते परन्तु समानाधिकरणे सति एव सूत्रे तथा तथा परिधयः वर्तन्ते येषां वशात् बहुव्रीहिगतानि उदाहरणानि एव अत्र सङ्गतानि भवन्ति परन्तु यत्र एतादृश तत्पुरुषसमासः उत्पन्नः उपस्थितः वर्तते कीदृशः कल्याणी माता तत्र विग्रहः कथं क्रियते कल्याण्याः माता कल्याणी माता षष्ठी समासः वर्तते तत्र पूर्वोत्तरपदयोः सामानाधिकरण्यमेव न सामानाधिकरण्यमेव नास्ति कुतः विभक्तिभेदात् स्पष्टतया ज्ञायते यद्यपि अन्यविधप्रकारेण अपि प्रकृते सामानाधिकरण्यं नास्ति परन्तु असामानाधिकरण्यज्ञानाय सद्यः प्रकृते विभक्तिभेदः इति एकः पर्याप्तः तेनैव ज्ञायते प्रकृते सामानाधिकरण्यं नास्ति अतः सामानाधिकरण्यं यदि नोच्येत सूत्रे तर्हि अन्यत् सर्वं यद्यदुक्तं वर्तते तत्सर्वम् अत्र वर्तते पूर्वपदं स्त्रीलिङ्गान्तं वर्तते भाषितपुंसकं वर्तते अनूनन्तं वर्तते परे च माता इति स्त्रीलिङ्गः प्रत्ययः वर्तते अतः अत्र पूर्वपदस्य पुंवद्भावः स्यात् यदि समानाधिकरणे इति नोच्येत समानाधिकरणे इति पदस्य अभावे सति तत्र कल्याणमाता इति अनिष्टः प्रयोगः स्यात् तत्तु न भवेत् इति कृत्वा तत्र कल्याणी माता नाम तत्र किमुच्यते समानाधिकरणे सत्येव पुंवद्भावः प्रकृते तु कल्याण्याः माता इत्यनयोः पदयोः सामानाधिकरण्याभावे पुंवद्भावस्य अप्रसक्तिः अतः कल्याणी माता इत्येव प्रयुज्यते इत्यर्थः अस्तु इदानीम् आयान्तु अग्रिमप्रत्युदाहरणं प्रति अग्रे किमुक्तं स्त्रियां किमिति इत्युक्तं सप्तम्यन्तस्य अयं प्रश्नः नाम स्त्रीलिङ्गप्रत्ययः यदि परे न भवति क्षन्तव्य स्त्रीलिङ्गे विद्यमानः शब्दः न तु प्रत्ययः विद्यमानः शब्दः यदि परे न भवति तदा कापत्तिः तदुच्यते तदा नाम स्त्रीलिङ्गभिन्ने पदे परतः अपि पुंवद्भावस्य प्रसक्तिः स्यात् या तु न अपेक्षिता अथवा यस्तु पुंवद्भावः एतादृश अवस्थायां नापेक्षितः अस्तु किमुदाहरणम् इति चेत् कल्याणी प्रधानं यस्य सः कल्याणी प्रधानः इति तत्र प्रत्युदाह्रियते तत्र कथयति अत्र प्रधानशब्दस्य नित्यनपुंसकत्वात् प्रधानशब्दः नित्यनपुंसकलिङ्गे भवति आम् समासादिषु प्रविष्टत्वात् तत्र तस्य लिङ्गान्तरं भवति यथा बहुव्रीहि समासे प्रवेशवशात् कल्याणी प्रधानः अन्यपदार्थविशेषणत्वात् तत्र पुंलिङ्गत्वं श्रूयते वस्तुतः प्रधानशब्दः नपुंसकलिङ्गे एव मुख्यार्थे यः प्रधानशब्दः उपयुज्यते एवं खलु तदैव कथयति प्रधानशब्दस्य नित्यनपुंसकत्वात् कल्याणी शब्देन सामानाधिकरण्ये अपि स्त्रीलिङ्गत्वाभावात् तस्मिन् परे पुंवत्वं नेति भावः स्त्रियाम् इति अतएव उक्तं खलु यदि स्त्रियाम् इति नोच्येत तर्हि प्रधानम् इत्येतादृशनपुंसकलिङ्ग नपुंसकलिङ्गे विद्यमाने शब्दे परतः
कल्याणी इत्यादीनां भाषितपुंसकानां पुंवद्भावे सति कल्याणप्रधानः इति अनिष्टप्रयोगः बहुव्रीहौ प्रसूयेत। स तु यथा न स्यात् तदर्थं सूत्रे स्त्रियाम् इति वचनं कर्तव्यम् इति भावः। इति तु एतावत्पर्यन्तं तत्र प्रत्युदाहरणविचाराः कृताः। इदानीं सूत्रे कश्चन निषेधः उक्तः वर्तते। सः कः निषेधः इति चेत् अपूर्णीप्रियादिषु इति अस्माभिः तत्पदं तस्य पदस्य विच्छेदादिकं पदविच्छेदादिकं पठितमेव। नाम तत्र पूर्ण प्रत्ययेन निर्मितः शब्दः स्त्रीलिङ्गे च भवति, तादृशः शब्दः यदा परे भवति तदा पुंवद्भावः न भवति। अपि च प्रियादिगणपठिताः शब्दाः यदा परतः भवन्ति बहुव्रीहौ तदापि पुंवद्भावः न भवति। प्रियादिगणे तत्र शब्दाः स्त्रीलिङ्गे पठिताः वर्तन्ते। अतः इदानीं क्रमशः एतद् निषेधद्वयमपि अस्माभिः चर्चनीयं वर्तते। कथयति पूरण्यान्त्विति पुंवत्वनिषेधोदाहरणे विशेषः वक्ष्यते इत्यर्थः। नाम पुंवद्भावस्य कश्चन निषेधः यः सूत्रे उक्तः वर्तते तत्र अस्ति कश्चन विशेषः, सः विशेषः आदौ ज्ञातव्यः इति। उदाहरणं निर्मातव्यमस्ति अस्माभिः। कल्याणी पञ्चमा रात्रयः इति। तत्र पूर्णार्थकसंख्या अग्रे भवति पञ्चमी इति उत्तरपदत्वेन। अतः कल्याणी इत्यस्य पुंवद्भावः सत्यपि स्त्रीलिङ्गे शब्दे पञ्चमी इति परे इति परतः पुंवद्भावः न भवति। कुतः? अपूर्णी प्रियादिषु इति निषेधसामर्थ्यात्। परन्तु कल्याणी पञ्चमा इत्यत्र तु पञ्चमी इति शब्दः उत्तरपदत्वेन न श्रूयते खलु। पञ्चमी इति पदम् उत्तरपदत्वेन न श्रूयमाणः वर्तते खलु। तत्र तु पञ्चमा इति शब्दः खलु उत्तरपदत्वेन श्रूयमाणः वर्तते इति चेत् तत्र काचिद् विशिष्टा व्यवस्था वर्तते, समासान्तप्रत्ययव्यवस्था काचिद् वर्तते। सा व्यवस्था आदौ ज्ञातव्या वर्तते। अतस्तदर्थं सूत्रारम्भः अस्ति क्रियमाणः। तत्र पञ्चमाध्यायस्य चतुर्थपादस्य षोडशोत्तरशततमं सूत्रं भवति। किं सूत्रं तद्? अपूरणी प्रमाण्योः इति। एवं खलु? तत्र पदच्छेदः एवम्। अबिति छेदः व्याख्यात्रा उच्यमानं वर्तते। नाम अप् एवं रीत्या तत्र पदविच्छेदः कर्तव्यः। नाम प्रथमं पदम् अप् इति वर्तते, प्रथमाविभक्तेः एकवचनान्तं तत्। अपि च सः प्रत्ययः अपि वर्तते, प्रत्ययः एव वर्तते। समासान्तश्च समासान्ताः इत्यस्मिन् अधिकारे इदं सूत्रं पठितमिति कृत्वा बहुव्रीहिसमासस्य अन्ते तत् पठ्यते। एवं खलु? तत्र उच्यते किम्? बहुव्रीहौ सख्यक्षणोः स्वाङ्गात् शच इत्यस्मात् बहुव्रीहि इत्यनुवर्तते। अस्तु, आदौ पदच्छेदमेव समग्रं पश्यामः। अग्रिमं पदं वर्तते पूरणी प्रमाण्योः। पूरणी च प्रमाणी च, पूरणी प्रमाण्यौ तयोः पूरणी प्रमाण्योः इति षष्ठी द्विवचनान्तः प्रयोगः भवति। इतरेतरयोगद्वन्द्वश्च तत्र समासे भवति। प्रकृते बहुव्रीहौ सख्यक्षणोः स्वाङ्गात् शच इत्यस्मात् सूत्रात् बहुव्रीहौ इत्यनुवर्तते। ततः समासान्ताः इत्यधिकारः अस्ति। तद्धिताः चतुर्थाध्यायः अधिकारः आरब्धः, स तु अस्ति एव ज्ञाप्रातिपदिकात्
इत्यपि आयाति। चतुर्थाध्यायादारभ्य एव पुनश्च प्रत्ययः परश्च इति सर्वमपि आयाति। तर्हि प्रकृते अनुवर्तनमपि ज्ञातम्, अधिकाराः अपि ज्ञाताः। अतः इदानीं सूत्रार्थकरणप्रपञ्चं प्रविशामः। किं कथयति व्याख्याता? बहुव्रीहौ सत्यक्षणोः स्वाङ्गात् शच इत्यतः बहुव्रीहौ इत्यनुवृत्तम् पूरणी प्रमाणीभ्यां विशेष्यते खलु। अतः तदन्तविधिः भवति, येन विधिस्तदन्तस्य। अतः अग्रे किमपि कथयति। किं स्त्रीलिङ्गनिर्देशात् पूर्णप्रत्ययान्तं स्त्रीलिङ्गम् इह गृह्यते। पूरणी इत्युक्तं खलु, स्त्रीलिङ्गे उक्तम्। अतः स्त्रीलिङ्ग नाम तादृशपूर्णार्थकप्रत्ययान्तः शब्दः एव प्रकृते ग्राह्यः। यः पूर्णार्थकप्रत्ययान्तः शब्दः स्त्रीलिङ्गे भवति। अत्रापि किञ्च अपूर्णी प्रियादिषु इत्यत्रापि, नाम स्त्रियाः पुंवद्भाषपुंसकादनो स्त्रियाम् अपूर्णी प्रियादिषु इत्यत्रापि अपूर्णी प्रमाण्योः इत्यत्रापि तादृश एव पूर्णार्थकप्रत्ययान्तः शब्दः ग्राह्यः यः स्त्रीलिङ्गे भवति। कुतः? पूरणी इति स्त्रीलिङ्गनिर्देशात् इति। तदाह किमाह? पूर्णार्थेत्यादिना अप्स्यादिति सूत्रार्थः द्रष्टव्यः। किमुच्यमानं वर्तते? पूर्णार्थप्रत्ययान्तं यत् स्त्रीलिङ्गं तदन्तात् प्रमाण्यन्ताच्च बहुव्रीहेः अपु स्यात्। नाम तादृशः बहुव्रीहिस्थं तादृशं पदं यस्मिन् तत्र उत्तरपदं यद् वर्तते तद् नाम पूर्णार्थप्रत्ययान्तं भवेत्, अपि च तत् स्त्रीलिङ्गे भवेत् खलु। अपि च तदन्तात् नाम तादृशः शब्दः यस्य अन्ते भवति। कीदृशः? पूर्णप्रत्ययान्तार्थः, पूर्णप्रत्ययान्तः अपि च स्त्रीलिङ्गे सः भवेत्। अपि च प्रमाण्यन्तात्, प्रमाणी शब्दः किं किम्? प्रमाण्यन्तात्, प्रमाणी इति च शब्दः यदा बहुव्रीहस्य बहुव्रीहि समासस्य अन्ते भवति, तदन्तात् तादृशान्तात् बहुव्रीहेः अप प्रत्ययः भवति इति तस्य अर्थः। तत्र पञ्चमीति उदाह्रियते। किम्? कल्याणी पञ्चमी यासान् रात्रीणां ताः कल्याणी पञ्चमाः रात्रयः इति। तर्हि तत्र कल्याणीसु पञ्चमीसु इति अलौकिकविग्रहः, अनेकमन्यपदार्थे इत्यनेन बहुव्रीहि समासः। किञ्च तत्र प्रातिपदिकसंज्ञा सुबुलुक् कल्याणी पञ्चमी इत्यवस्थायां तत्र समासान्तः प्रत्ययः वक्ष्यते इत्यनेन पठ्यमानेन सूत्रेण अप इति। ततः पूर्वं व्याख्यात्रा उच्यमानं वर्तते पञ्चानां पूरणी इत्यर्थः। नाम पञ्चमी इत्यस्य कः अर्थः? पञ्चानां पूरणी इति। कुतः? तस्य पूरणे डट् इति। पञ्चन् इति शब्दात् तत्र डट् प्रत्ययः विधीयते। पञ्चन् डट्, डटः एतत् सर्वं तद्धितप्रकरणे विस्तरेण पठिष्यते। परन्तु प्रकृते पञ्चमी इत्यस्य स्त्रीत्वम् अवगन्तव्यम्, कथं तस्य सिद्धिः जाता वर्तते तद्विषये, नाम पूर्णार्थकत्वं कथं वर्तते तद्विषये सरलतया सर्वोऽपि प्रक्रियाक्रमः चिन्तयितुं शक्यते। एवं किल? तर्हि तत्र तस्य पूरणे डट् इत्यनेन डट् प्रत्ययः का स्थितिः जाता? पञ्चन् डट्, डटः अवशिष्यते। ततः नान्तादसङ्ख्यादेर्मट् इति, नाम नान्तः यः शब्दः वर्तते संख्याशब्दः, अपि च सः असङ्ख्यादिः भवतु। प्रकृते वयं पश्यामः पञ्चन् इति शब्दः नान्तः शब्दः वर्तते, संख्याशब्दः वर्तते, असङ्ख्यादिश्च वर्तते। नाम तस्मात् पूर्वं पुनः कश्चन अन्यः संख्यावाचकः शब्दः नास्ति। अतः तस्य नाम डटः मडागमः, मट् इति आगमः, मट् अस्ति टित्, अतः डटः आद्यवयवत्वात् पूर्वम् आगत्य तिष्ठति।
नाम आद्यावयवत्वेन तिष्ठति, आद्यवयवत्वेन तिष्ठति, अतः डटः पूर्वं मट आगत्य तिष्ठति, अतः म अ इति स्थितिः जायते। आहत्य का स्थितिः जायते? पंचन म अ। नलोपः भवति नलोपः प्रातिपदिकान्तस्य इत्यनेन। कुतः? यतः तस्य पञ्चनित्यस्य पदत्वमपि वर्तते। कुतः? स्वादिष्व सर्वनामस्थाने इत्यनेन। अतः पंचन म अ नलोपानन्तरं पंच म अ पंचम इति आयाति। पंचम इति शब्दः टिदन्तः नाम टित् प्रत्ययान्तः किञ्च अकारान्तोऽपि वर्तते इति कृत्वा टिड्ढाणैन्द्वय सजदग्नैमात्र च तय ठक्ठैं कैं करपः इत्यनेन सूत्रेण ञीप्। अतः पंचम इ इत्यवस्थायां तत्र भत्वात् पंचमिति इत्यत्र मकारोत्तरवर्तिनः अकारस्य लोपः। पंचम इ पंचमी। पुनः विशिष्टत्वात् सुप्रत्ययः आयाति। तस्य लुकि सति हल्ङ्यादिना लोपे सति तत्र पंचमी इति रूपं सिद्ध्यति इत्यर्थः। एवं खलु? कथयति कल्याणी पंचमा रात्रयः इति। अधुना उदाहरणे प्रविशति। इह बहुव्रीहौ कृते कल्याणी पंचमा रात्रयः इत्यत्र कल्याणी पंचमी यासाम् इति विग्रहापन्ने बहुव्रीहौ कथयति। पंचमी शब्दे पूर्णप्रत्ययान्ते परे नाम पूर्णप्रत्ययान्तः सः वर्तते। कल्याणी शब्दस्य पुंवत्वनिषेधः। कुतः? अपूर्णी प्रियादिषु इति यत् निषेधः स्त्रियाः पुंवद्भाषित इति सूत्रे उक्तः वर्तते। पुंवद्भाव निषेधः जातः। का स्थितिः आयाता? कल्याणी पंचम इति स्थितिः लब्धा। कल्याणी पंचम इत्यवस्थायां तत्र पठितेन सूत्रेण सद्य एव पठितेन सूत्रेण केन? अपूर्णी प्रमाण्योः इत्यनेन समासान्तः अप् इति प्रत्ययः तद् कथयति। समासान्तस्तद्धितः अप् समासान्तस्तद्धितः। का स्थितिः जाता? कल्याणी पंचम खलु? कल्याणी पंचम इत्यवस्थायां तत्र सवर्णदीर्घः कल्याणी नैव कल्याणी पंचम अ इत्यवस्थायां नैव। का स्थितिः? कल्याणी पंचमी इति स्थितिः खलु आसीत्। सत्यं। कल्याणी पंचमी अ इति अ नाम अपः अ समासान्तस्य अ अवशिष्यते। कल्याणी पंचमी अ इत्यवस्थायां यस्य च इत्यनेन ईकारस्य लोपः कल्याणी पंचम अ इति लभ्यते समासान्तप्रत्यये योजनेन। कल्याणी पंचम इति आयाति। अकारान्तत्वं लभ्यते। अकारान्तत्वात् अजाद्यतष्टाप् इत्यनेन टाप् भवति। कल्याणी पंचम आ तदेव यस्येति च इति इकारलोपः इत्यनेन इकारलोपः अस्माभिः पूर्वमेव सूचितः। तेन इकारलोपानन्तरम् एषा व्यवस्था लभ्यते। अतः अकारान्तत्वात् टापि कल्याणी पंचम आ कल्याणी पंचमा पुनः सुप्रत्यय जस् प्रत्ययः भवति बहुवचने। लता लते लताः इतिवत् कल्याणी पंचमाः इति रूपं तत्र सिद्ध्यति। तच्च कल्याणी पंचमाः इति च प्रयोगः रात्रयः इत्यस्य विशेषणत्वेन तिष्ठति। अतः रात्रयः तत्र बहुवचने अस्ति इति कृत्वा कल्याणी पंचमाः इत्यपि बहुवचने एव प्रयुज्यते। कल्याणी पंचमा रात्रयः इत्यत्र मूले तु तत्र विसर्गश्रवणं नास्ति। कुतः? सन्धिकार्यवशात् इति। कल्याणी पंचमा जस् कल्याणी पंचमास् सुप्रत्ययः क्षन्तव्यः। जस् इत्यस्य स इत्यस्य रुत्वं र इति अवशिष्यते। रोरि इत्यनेन तस्य लोपः। कुतः? रात्रयः इति अग्रे र वर्तते। लोपानन्तरं ढ्रलोपे पूर्वस्य दीर्घोणः इत्यनेन पर्जन्यवल्लक्षणप्रवृत्त्या कल्याणी पंचमा इत्यत्र आकारस्य तत्र आत्वमेव भवति नाम दीर्घत्वमेव भवति। यद्यपि प्रयोजनमन्यत्र परन्तु प्रकृते पर्जन्यवल्लक्षणप्रवृत्तिरवगन्तव्या। अतः कल्याणी पंचमा रात्रयः इति प्रयोगः सिद्ध्यति इत्यर्थः। एवं खलु? तर्हि प्रथमस्य निषेधस्य इदं प्रयोजनम् अत्र अस्माभिः दृष्टम्।
अपूर्णी प्रियादिषु इत्यत्र निषेधद्वयम् पूर्णार्थके पूर्णान्ते स्त्रीलिङ्गे शब्दे परतः अपि च प्रियादिगणपठितशब्दः यदा परतः भवति तदापि पुंवद्भावस्य निषेधः वक्तव्यः। स तु निषेधः अस्माभिः किञ्चित् अग्रे पठिष्यते। ततः पूर्वम् अन्येऽपि केचन विचाराः पूर्णप्रत्ययान्ते परतः पुंवद्भावनिषेधसम्बद्धाः अस्माभिः अत्र कर्तव्याः वर्तन्ते। भवतु उदाहरणं साधितं पुंवद्भावनिषेधः प्रपञ्चितः कल्याणी पञ्चमाः रात्रयः इत्यस्य च अर्थः अपि अस्माकं बुद्धौ वर्तते। नाम रात्रयः वर्तन्ते, काश्चन रात्रयः वर्तन्ते, तासु रात्रिषु पञ्चमी या रात्रि वर्तते सा कल्याणी वर्तते। अतः पञ्चमी रात्रि नाम कल्याणी पञ्चमी भवति यासां रात्रिणां ताः रात्रयः कल्याणी पञ्चमाः भवन्ति, न तु कल्याण पञ्चमाः भवन्ति इति अस्माभिः उदाहरणस्य अर्थः अपि ज्ञायते। तत्र कश्चन विचारः सर्वादीनि सर्वनामानि इति तत्र सर्वादीनि इति बहुव्रीहि पदमादाय मूले एव यः कश्चन विचारः उपस्थाप्यते ग्रन्थकारेण व्याख्यातृग्रन्थकारेण व्याख्यात्रा तादृशः एव कश्चन विचारः समानः एव सदृशः एव विचारः प्रकृतेऽपि क्रियमाणः वर्तते। भवतु किं कथयति इति शृणुमः। अवश्यं तत्र अवगमनं भवति यदि ध्यानेन वयं शृणुमः। कथयति ननु पञ्चमी रात्रिः अन्यपदार्थ प्रविष्टा वा न वा पृच्छति। नाम पंचमी कल्याणी पंचमी यासान् रात्रिणां पंचमी का पंचमी अपि रात्रिरेव खलु वर्तते काचित्। नाम प्रथमा रात्रि, द्वितीया रात्रि, तृतीया रात्रि, चतुर्थी रात्रिः, पंचमी रात्रिः। तत्र पृच्छति आदौ प्रश्नं करोति। नाम पंचमी रात्रिः अन्यपदार्थ प्रविष्टा वा न वा। यथा सर्वादीनि तत्र सर्वनामानि तत्र सर्व आदौ येषां शब्दरूपाणां तानि शब्दरूपाणि सर्वादीनि तत्र सर्वशब्दः अन्यपदार्थप्रविष्टः भवति। सर्वादयः कश्चन गणः तत्र सर्वशब्दः अस्ति एव खलु। तद्वद् अत्रापि पृच्छति किं पंचमी रात्रिः अन्यपदार्थ नाम पंचमी या रात्रिः वर्तते सा अन्यपदार्थप्रविष्टा वा न वा प्रविष्टा अथवा न इति। तर्हि तत्र आद्यः प्रश्नः क्रियते प्रविष्टा वा इति। अन्त्यः नाम अन्यः कश्चन प्रश्नः क्रियते न वा न प्रविष्टा वा इति। प्रविष्टा वा न वा इति प्रश्नद्वयं कृतवान् एतेन। नाम एषा युक्तिः वर्तते, एषा व्याख्यानयुक्तिः वर्तते। अपि च व्याख्यातुः कस्यचित् विषयस्य बोधनाय प्रयुज्यमाना काचित् युक्तिः वर्तते। तत्र कथयति किं नाद्यः नाम यः भवता पूर्वं प्रथमः यः प्रश्नः कृतः तस्य अयम् इदं समाधानम् उच्यते। नाद्यः नाम न प्रविष्टा इति। कुतः तत्र कथयति तस्याः समस्यमानपदार्थत्वेन पंचमी इति यदुक्तं समासः कयोः मध्ये क्रियमाणः वर्तते कल्याणी अपि च पंचमी इत्यनयोः। तत्र कथयति तस्याः समस्यमानपदार्थत्वेन तदन्यत्व अनुपपत्तेः नाम न प्रविशेत् खलु। कुतः नाम समस्यमानपदार्थाः तु अन्यपदार्थप्रधाने न प्रविशन्ति। अतएव तत्र उच्यते अन्यपदार्थप्रधानत्वं बहुव्रीहेः भवति। यदि समस्यमानपदार्थः एव अन्यपदार्थे अपि प्रविशेत् तर्हि तस्य अन्यपदार्थप्रधानत्वम् एव न स्यात् खलु। एवं खलु। अतः
न न भवति। नाम यः प्रश्नः कृतः कः, नाम पञ्चमी रात्रिः अन्यपदार्थप्रविष्टा वा न प्रविशति। कुतः? बहुव्रीहेः अन्यपदार्थप्रधानत्वात्। तत्र तु अन्यः एव कश्चन पदार्थः गृहीतः भवति। अतः समास घटकपदम् अन्यपदार्थे न प्रविशति इति कृत्वा इति नियमेन अत्र पञ्चमी रात्रिः अन्यपदार्थे न प्रविष्टा इति आद्यः यः प्रश्नः तस्य उत्तरम् इदं दीयते। एवं खलु? अग्रे उच्यते नान्त्यः न वा इति यदुक्तं, नाम न प्रविशति इत्युक्तं, पृष्टवान् वा नान्त्यः कथयति अग्रे पञ्चम्याः रात्रेः अन्यपदार्थ प्रवेशाभावे, नाम पञ्चम्याः नाम पञ्चमी इति रात्रेः, नाम पञ्चमी रात्रि इत्यत्र पञ्चमी इत्यस्य अन्यपदार्थप्रवेशस्य प्रवेशः एव यदि न स्यात् प्रवेशाभावे कल्याणी पञ्चमा इति समासात् पञ्चमीं रात्रिं विना, नाम कल्याणी पञ्चमा इति तत्र यः समासः क्रियमाणः वर्तते इति समासात्, नाम समासः यः कृतः वर्तते तस्मात् पञ्चमीं रात्रिं विना, नाम पञ्चमी इति शब्दस्य यदि अन्यपदार्थे प्रवेशः एव न जातः तर्हि पञ्चमीं रात्रिं विना चतुर्णामेव बोधः पत्तौ, तर्हि पञ्चानां रात्रीणां तत्र बोधः न भविष्यति। अथवा पञ्चमी या रात्रिः वर्तते तस्याः पञ्चम्याः रात्रेः बोधः न भविष्यति। कुतः? पञ्चमी इत्यस्य अन्यपदार्थे अप्रवेशात्, अपि तु चतुर्णामेव तत्र बोधः भविष्यति। एवं खलु? प्रकृते अपि एषः अत्र प्रयोगः किञ्चित् समीकर्तव्यः इति मम भाति। चतुसॄणाम् इति वक्तव्यम्, नाम चतुसॄणां रात्रीणाम् इति मम भाति। अग्रे कश्चन सङ्गतिप्रकारः बुध्येत यदि तर्हि चिन्तयिष्यामः। सद्यः अत्र चतुसॄणाम् इत्येव चिन्तयन्तु। एकक्षणं फुट्नोट् अपि ददामि। चतुसॄणाम् इति खलु? तर्हि तत्र अस्माकं विचारधारा या प्रवर्तते तस्यां धारायां पुनः प्रविशामः। तर्हि पञ्चमी इत्यस्य यदि अन्यपदार्थप्रवेशः एव न स्यात् खलु, तर्हि पञ्चमीं रात्रिं विना, नाम पञ्चमी इत्यस्य अन्यपदार्थे यदि प्रवेशः एव नास्ति तर्हि चतुसॄणामेव रात्रीणां बोधापत्तिः, नाम चतुसॄणामेव रात्रीणां तत्र बोधः स्यात्। पञ्चमी या अस्ति तस्याः तु बोधः एव न स्यात्। याः रात्रयः वर्तन्ते ताः कीदृश्यः? नाम यासु रात्रिषु पञ्चमी कल्याणी वर्तते। तर्हि तत्र पञ्चमी इति अन्यपदार्थप्रवेशः एव यदि नास्ति पञ्चमी इति पदस्य, अथवा पञ्चमी रात्रिः या वर्तते तस्याः अन्यपदार्थे यदि प्रवेशः एव नास्ति तर्हि पञ्चमीं विहाय अन्याः या सन्ति चतस्रः ताः कल्याण्यः वर्तन्ते इति एतादृशबोधापत्तिः स्यात्। पञ्चम्यास्तु न स्यात्। कुतः? अग्रे बोधापत्तौ किं कथयति? अग्रे बोधापत्तौ पञ्चमपदस्य असङ्गत्यापादानात्, असङ्गति आपादनात्, पञ्चमपदस्य असङ्गत्यापादनात् इति चेत् सत्यम्, सत्यं भवता शङ्कितम्। नाम यदि पञ्चमेति शब्दस्य प्रकृते अन्यपदार्थप्रधानत्वं यदि न स्यात् तर्हि चतुसॄणामेव तत्र बोधः स्यात्। नाम चतुसॄणां रात्रीणामेव बोधः स्यात्। पञ्चम्यास्तु या कल्याणी वर्तते यत्कारणेन इमाः रात्रयः कल्याणी पञ्चमाः जाताः वर्तते तत्र पञ्चम्याः तु परिगणनमेव न स्यात्, तस्याः कल्याणित्वमेव तत्र न स्यात्। एवं खलु? चतुर्णामेव बोधः स्यात्, पञ्चम्यास्तु तत्र बोधः न स्यात् इति चेत् सत्यं, सत्यं भवता शङ्कितम्। एतावत्पर्यन्तं पूर्वपक्ष एव आसीत्। तत्पूर्वपक्षमादाय इदानीम् अग्रे तत्र विचारः कर्तव्यः वर्तते। अपि च प्रधानः विचारः एषः एव, नाम अन्यपदार्थे बहुव्रीहि घटकपदानां निवेशः न भवति खलु, अतः एव अन्यपदार्थत्वं तस्य भवति।
तर्हि प्रकृते पंचमी इत्यस्य यदि अन्यपदार्थनिवेशः न स्यात् तर्हि आद्यानां चतुस्रणामेव तत्र रात्रिणां बोधः स्यात् कल्याणी पंचमासु रात्रिषु। परन्तु अपेक्षितस्तु बोधः पंचम्याः। अतः कथम् अत्र समाधानम् इति चेत् प्रकृते क्वचित् बहुव्रीहौ अन्यपदार्थे अपि निवेशः भवति समस्यमानपदानां। यथा सर्वादीनि इत्यत्र बहुव्रीहौ अन्यपदार्थे अपि प्रवेशः सर्व इत्यस्य भवति। अतएव सः तद्गुणसंविज्ञानबहुव्रीहिः इत्युच्यते। अस्तु, तद्गुणसंविज्ञान बहुव्रीहि विषये किञ्चित् पश्चात् वदिष्यामि एतद्विचारसमाप्तेः परं। वस्तुतः तद्गुणसंविज्ञान बहुव्रीहेः एव अत्र प्रपञ्चम् अस्माभिः क्रियमाणम् अस्ति। तत्र उच्यते इति चेत् सत्यम्, नाम सत्यं भवता उक्तम्। अस्तु, तर्हि तत्र समाधानं यद्वर्तते तत्र समाधानं वयं पूर्वपक्षविचारपूर्वकं पुनरेकवारं वयम् अग्रिमे पाठे करिष्यामः। अद्य एतावत्पर्यन्तं भवन्तः पूर्वपक्षमेव सम्यक्तया बुद्धौ विचारयन्तु, स्थापयन्तु। तस्य उत्तरपक्षत्वेन समाधानम् अग्रिमपाठे वक्ष्यते। अद्य तावत् एतावदेव वयं पठित्वा अत्रैव पाठाय विरामं यच्छन्तः स्मः। भवतु मङ्गलम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।